ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हल् सन्धिप्रकरणं पठन्तः स्मः। अस्य हल् सन्धिप्रकरणस्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः सम्पन्नः। अस्मिन् पञ्चमे पाठे अस्माभिः सर्वादौ तत्र प्रत्यये भाषायां नित्यम् इति वार्तिकस्य उदाहरणानि दृष्टानि। तत्र तन्मात्रम् इति एकम् उदाहरणं दृष्टं, चिन्मयम् इति च अपरम् उदाहरणं दृष्टं। तत्र मात्रच इति प्रत्यये परतः तद् इति दकारस्य, मयट् इति प्रत्यये परतः चित् इति तकारस्य च नित्यतया एव अनुनासिकः नकारः भवति इति अस्माभिः तत्र पठितम्। तन्मात्रं चिन्मयम् इति उदाहरणद्वयं साधितं। पूर्वं तु तत्र उदाहरणम् अस्माभिः साधितम् आसीत् षण्णाम्। नाम षण्णाम् इत्यत्रापि नाम् इति परतः प्रत्यय एव भवति इति कृत्वा तत्र नित्यतयैव अनुनासिकः ज्ञेयः। आम्, षण्णवतिः षण्णगरयः इत्यत्र तु तत्र विकल्पेनापि अनुनासिकविधानं शक्यते। अतः षड्नवतिः इति षड्नगरयः इति वा प्रयोगः तत्र युज्येत इति। तत्र नवतिः अपि च नगरी अनयोः प्रत्ययत्वं नास्ति इति कृत्वा नित्यतया अनुनासिकविधानं कर्तुं नैव शक्यते इति अस्माभिः तत्र ज्ञातम्। तत्रैव विशिष्टः कविप्रयोगः, अथवा यद्यपि कविनापि कृतः परन्तु संस्कृतवाङ्मये सत्सु अनुनासिकस्य निमित्तेष्वपि यत्र अनुनासिकविधानं न भवति तद् ककुदुमन्तः इति, मदोदग्राः ककुदुमन्तः इति यः प्रयोगः कृतः तत्र ककुद् इत्यत्र यः दकारः, तस्य दकारस्य स्थाने यद्यपि विकल्पेन अनुनासिकेन भाव्यं, परन्तु तत्र अनुनासिक एव न भवति। कुतः? यवादिगणे दकारनिपातनात्। वस्तुतः विकल्पेन अनुनासिकेन न भाव्यं, क्षन्तव्यः, नित्यतया एव अनुनासिकेन भाव्यं। सः च तत्र प्रत्यये भाषायां नित्यम् इत्यनेन एव स्यात्। कुतः? यतः ककुद् इति शब्दात् परतः मतुप् इति प्रत्ययः वर्तते। तस्मिंश्च प्रत्यये मकारः अनुनासिकः वर्तते इति कृत्वा ककुद् इत्यत्र विद्यमानः यः यररूपः दकारः तस्य नित्यतया अनुनासिकः स्यात् इति अस्माभिः तत्र प्राप्तस्य तस्य नित्यानुनासिकस्य यवादिगणे पाठसामर्थ्यात् नवा अनुनासिकाभावः उच्यते। अतः ककुदुमन्तः इति प्रयोगः साधुरेव सूत्रकारेण अथवा महर्षिणा पाणिनिना गणपाठे स्वयं तत्र उक्तं वर्तते। सम्यक्। ततः परम् अस्माभिः सूत्रं पठितं तोर्लि। तवर्गस्य लकारे परे परसवर्णः स्यात् इति तस्य अर्थः। तल्लयः इति रूपं सिद्ध्यति। तद् लयः तल्लयः, तत्र दकारस्य स्थाने परसवर्णत्वेन लकारः एव आगच्छति। यत्र तु पदस्य अन्ते अयं तवर्गः तत्र अनुनासिकः वर्तते,
तस्मात् लकारे परे तस्य अनुनासिकस्य नकारस्य स्थाने तत्र अनुनासिक एव लकारः भवति। यतः लकारस्य भेदद्वयं, न अनुनासिकः निरनुनासिकश्च। अतः विद्वान् लिखति इत्यत्र नकारस्य स्थाने अनुनासिकः एव लकारः भवति। विद्वान् लिखति इत्येव तत्र उच्यते। समीचीनं। तत्र नकारस्य अनुनासिकः नकारः इति भवति इत्युक्तम्। ततः परम् उदस्थास्तम्भोः पूर्वस्य इति सूत्रम् अस्माभिः तत्र आरब्धम्। तस्य सूत्रस्य पदच्छेदः कृतः, पदपरिचयः प्राप्तः, अनुवृत्तिविचारः कृतः, सूत्रार्थश्च उदः परयोः स्थास्तम्भोः पूर्वसवर्णः स्यात् इत्येवं रीत्या दृष्टः। आदेः परस्य इति परिभाषया स्था इत्यस्य आद्यस्य एव सकारः, स्तम्भ इत्यस्य चापि आद्यस्य एव सकारस्य तत्र पूर्वसवर्णः भवति इति। नाम स्था इत्यस्य यः आद्यः सकारः तस्य, स्तम्भ इत्यस्य च आद्यः सकारः यः तस्य एव स्थाने तत्र पूर्वसवर्णविधानं भवति इति तत्र अस्माभिः पठितायाः परिभाषायाः आदेः परस्य इत्यस्याः सहकारेण अस्य उदस्थास्तम्भोः पूर्वस्य इति सूत्रस्य अर्थः स्फुटतया ज्ञातः। सम्यक्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। स्थास्तम्भोः इति पवर्गीयोपधनिर्देशस्य उभयसाधारणत्वात् इति। नाम तत्र विचारः आसीत्, अत्र ष्टभिधातुः स्वीक्रियेत वा स्तम्भुधातुः स्वीक्रियेत वा। यतः ष्टभि इत्यत्र षकारस्य सत्वं विधाय इदित्वा नुमं च कृत्वा स्तम्भ इत्येव शिष्यते। स्तम्भु इति धातोः उकारस्य इति संज्ञां विधाय स्तम्भ इत्येव अवशिष्यते। अतः उभयोः धात्वोः कतरः धातुः अस्माभिः स्वीकरणीयः इति जिज्ञासायां तत्र प्रतिपादितम् अस्माभिः यत् यः कोऽपि धातुः अत्र विशेषनिर्देशाभावे स्वीकर्तुं शक्यते स्थास्तम्भोः इत्यत्र। समीचीनं। नाम यस्य कस्यापि धातोः ल्युडन्तः प्रयोगः प्रकृते स्वीकर्तुं शक्यते, ष्टभि वा स्तम्भु वा। यतः ष्टभि इत्यस्यापि ल्युडन्तं स्तम्भनम् इत्येव रूपं भवति, स्तम्भु इत्यस्यापि ल्युडन्तं स्तम्भनम् इत्येव रूपं भवति। अतः यस्य कस्यापि उभयोः मध्ये अत्र ग्रहणं शक्यं कर्तुम् इति उक्तम्। समीचीनं। ततः परं तत्र एतावान् विशेषः अस्माभिः गतपाठे पठितः। एवञ्च हल्सन्धिप्रकरणस्य पञ्चमः एषः पाठः गतपाठः आसीत्। इदानीं हल्सन्धिप्रकरणस्य तत्र षष्ठः पाठः भवति आरब्धः। स च तस्मिंश्च पाठे वयं व्याख्यातुः तत्र अग्रिमां पङ्क्तिम् आश्रित्य अग्रिमेषु विचारेषु प्रविशामः। सम्यक्। स्थितिः वर्तते उद् स्थानम् एकस्य प्रयोगस्य, द्वितीयस्य प्रयोगस्य स्थितिः वर्तते उद् स्तम्भनं युगपत् रूपद्वयम् अपि अस्माभिः स्वीकृत्य रूपसिद्धिः करिष्यते। सिद्धान्तपूर्वकं रूपसिद्धिः करिष्यते। नाम सिद्धान्तकौमुदीग्रन्थस्य अथवा वैयाकरणसिद्धान्तकौमुदीग्रन्थस्य वैशिष्ट्यम् इदमेव यत् तत्र अत्र प्रक्रिया वर्तते, परन्तु सिद्धान्तविवेचनपूर्वकं प्रक्रिया वर्तते। प्रक्रिया सिद्धान्तं विना पूर्तिं न याति, सिद्धान्तश्च प्रक्रियां विना नावगम्यते, न पूर्तिं याति। अतः उभयोः अपि अपेक्षा भवति।
तच्च अपेक्षाद्वयम् अपि अत्र पूर्तिं गच्छति। समीचीनम्। एवञ्च तत्र व्याख्याता कथयति अग्रे, ननु उद् स्थानम् इत्यत्र सकारस्य पूर्वसवर्णविधौ पूर्वनिमित्तं दकारः। समीचीनम्। उद स्थानम् इत्यत्र चर्चा क्रियमाणा अस्ति आदौ। नाम उदस्थानम् इत्यवस्थायां सूत्रेण किम् उच्यते, किं कर्तव्यमिति तस्य अर्थं पश्यन्तु एकवारम् इतोपि। उदः परयोः स्थास्तम्भोः पूर्वसवर्णः स्यात्। सम्यक् तदेव अत्र कथयति व्याख्यायाम्। उद स्थानम् इत्यत्र सकारस्य पूर्वसवर्णविधौ पूर्वनिमित्तं दकारः। एवं खलु, स्थानम् इत्यत्र यः सकारः तस्य पूर्वसवर्णः कर्तव्यः, तर्हि तस्मात् पूर्वं कः अस्ति इति सर्वादौ द्रष्टव्यं खलु। तर्हि तत्र सः भवति दकारः। अग्रे कथयति तत्सवर्णाश्च, पूर्वस्य सवर्णः भवति इत्यर्थः। तर्हि पूर्वः कः? दकारः। तस्य सवर्णाः के इति चेत् त थ द ध नाः पञ्च एव। तस्य सवर्णाः पञ्च सन्ति। कुतः? दन्तस्थानसाम्यात् स्पृष्टप्रयत्नसाम्यात् लुतुलसानां दन्ताः इति अस्माभिः पठितं खलु। कादयो मावसाना स्पर्शाः तत्र स्पृष्टं प्रयत्नं स्पर्शानाम् इति खलु इत्यपि खलु पठितम् अस्माभिः। अतः पञ्च एव अस्य दकारस्य सवर्णवर्णाः भवन्ति। यद्यपि दकारः स्वयमेव तेषु पञ्चसु अपि अन्यतमः एकः वर्तते। तत्र उच्यते न तु लुकारः सकारश्च, परन्तु लुवर्णः सवर्णश्च तत्र साम्यं न भजते। कुतः? कथयति तयोः स्थानसाम्ये अपि विवृतप्रयत्नभेदात्। सावर्ण्यस्य कृते तु उच्चारणस्थानसाम्यमपि अपेक्षितं, प्रयत्नसाम्यमपि अपेक्षितं। प्रकृते तु उच्चारणस्थानसाम्यमपि नास्ति, प्रयत्नसाम्यमपि नास्ति। तथा अस्ति स्थितिः। काभ्यां सह लुकारसकाराभ्यां सह अन्ये ये सन्ति तथ दधनाः, तैः पञ्चभिः सह तु अस्य दकारस्य यः दकारः क्व उद्स्थानम् इत्यत्र सकारात् पूर्वं विद्यमानः दकारः तस्य सावर्ण्यम् अन्यैः सह तु अस्ति। समीचीनम्। लुकारसकाराभ्यां कुतः नास्ति तत्कारणम् उक्तमेव प्रयत्नभेदात् इति। अग्रे कथयति नापि लकारः लुतुलसानाम् इति खलु उक्तं। तर्हि लकारस्यापि तत्र सावर्ण्यमस्ति वा न वा इति परिशीलनीयं। नास्ति। कुतः नास्ति? ईषत्स्पृष्टत्वात्। लकारः ईषत्स्पृष्टः वर्तते। यरलवाः अन्तस्थाः ईषत्स्पृष्टमन्तस्थानाम् इति अस्माभिः पूर्वं पठितमस्ति। अतः लकारोऽपि अस्य दकारस्य सवर्णी न भवति। कथयति एतदतिरिक्ताश्च सर्वे वर्णाः भिन्नस्थानकत्वात् न दकारसवर्णाः। एतान् अतिरिच्य, कान् अतिरिच्य? तथ दध न इति, तथ धन अपि च लु अपि च तत्र लकारः च सकारश्च, एतान् वर्णान् विहाय अन्ये ये वर्णाः सन्ति
तेषां तु सर्वथा सवर्णसंज्ञा दकारेण सह नास्ति। कुतः? भिन्नस्थानकत्वात्। तेषां सर्वथापि स्थानभेदः वर्तते। अस्माकं कृते तु सावर्ण्यप्रतिपादनाय तत्र अपेक्षितः अस्ति तादृशः यस्य येन सह अस्य दकारस्य प्रयत्नसाम्यमपि स्यात्, किञ्च स्थानसाम्यमपि स्यात्। अतः कथयति अग्रे, ततश्च पूर्वनिमित्तभूतदकारसवर्णाः तथदधनाः पञ्चापि सकारस्य प्राप्ताः। पूर्वस्य सवर्णाः पूर्वसवर्णाः, ते पूर्वसवर्णाः प्रकृते स्था इत्यस्य सकारस्य स्तम्भ इत्यस्य च सकारस्य भवेयुः इति सूत्रेण उच्यते। परन्तु पूर्वः कः? दकारः। तस्य पञ्च सवर्णवर्णाः के? तथदधन एते पञ्च वर्तन्ते एव। कुतः? स्थानसाम्यमपि अस्ति, प्रयत्नसाम्यमपि अस्ति। अतः पञ्च अपि एते सकारस्य प्राप्ताः। तर्हि तत्रुच्यते। परन्तु पञ्च तु अपेक्षन्ते। यदि पञ्चापि सकारस्य प्राप्ताः तर्हि उत्थानम् इति रूपं न भविष्यति। किं भविष्यति? उदतथदधनाथानम् उदतथदधनथानम् इति अनिष्टः प्रयोगः भविष्यति। प्रयोगः तु कः अपेक्षितः? उत्थानम् इत्येव अपेक्षितः। अतः तत्र कथयति, स्थानीभूतसकारेण दन्तस्थानतः आन्तर्यस्य पञ्चस्वपि अविशिष्टत्वात्। नाम पञ्चपि प्राप्तः। कुतः? यत् स्थानीभूतः कः अस्ति? सकारः अस्ति। सः क्व वर्तते? स्थानम् इत्यस्य वर्तते। सरूपेण पठितः अस्ति तत्र स इति। अतः तस्य उच्चारणस्थानं दन्तः। एतेषां पञ्चानामपि उच्चारणस्थानं दन्तः एव अस्ति खलु। एते च पञ्च, यः पूर्वः वर्तते कः? दकारः, तस्य सवर्णिनः सन्ति। यद्यपि एकः एतेषु तत्सदृशः दकारः अपि अस्ति। अतः तस्य तु विधानं भवितुं नार्हति, अथवा कुतः न अर्हति इति ज्ञास्यते अग्रे। सम्यक्। तर्हि पञ्चस्वपि तत्र अविशिष्टत्वात्, नाम पञ्चसु अपि दन्तः इत्येव उच्चारणस्थानं समानरूपेण वर्तते, यत् सकारस्य उच्चारणस्थानं वर्तते। अतः एवं रीत्या तत्र समस्या का नाम, कश्चन एकः वर्णः यः अपेक्षितः अस्ति सः न प्राप्नोति सकारस्य स्थाने। तत्रापि ये प्राप्यमाणाः वर्तन्ते ते पञ्च अपि सन्ति, ते अपि पूर्णतया सावर्ण्यमादाय न प्राप्यमाणाः सन्ति। ते तु केवलं दन्तस्थानसाम्यमादाय एव प्राप्यमाणाः सन्ति। एवं खलु। अतः अत्र अग्रे युक्तयः वक्ष्यन्ते। अग्रे कथयति व्याख्याता, आभ्यन्तरप्रयत्नतः आन्तर्यस्य च पञ्चस्वपि अभावात् इति। स्थानसाम्येन पञ्चभिः सह अपि समानता वर्तते। कस्य? सकारस्य। परन्तु आभ्यन्तरप्रयत्नेन तु केनापि सह समानता नास्ति। तथदधन एते तु स्पृष्टप्रयत्नाः वर्तन्ते। सकारस्तु तत्र सशसहाः ऊष्माणः, तत्र ऊष्मणं स्वराणां विवृता, तत्र ऊष्माणः स्वराः विवृताश्च भवन्ति इति अस्माभिः पठितम्। तत्र विवृतम् ऊष्मणां स्वराणां च, शशसहाः ऊष्माणाः विवृतम् ऊष्मणां स्वराणां च। अतः
प्रयत्नभेदः अस्ति। सम्यक्। अतः पञ्च अपि प्राप्ताः। तर्हि पञ्च तु नापेक्षिताः वर्तन्ते। अग्रे कथयति व्याख्याता, स्थानीभूतसकारस्य विवृतप्रयत्नत्वात्, अधुनैव उक्तं मया, सकारस्य आभ्यन्तरप्रयत्नः विवृतः वर्तते। कथयति, एतेषां च पञ्चानां स्पृष्टप्रयत्नत्वात्, एतेषाम् आभ्यन्तरप्रयत्नः स्पृष्टः वर्तते, अयं क्लेशः वर्तते। अतः तत्र, अग्रे कथयति, अतः अत्र बाह्यप्रयत्नतः एव आन्तर्यमादाय पञ्चसु अन्यतमव्यवस्थाम् आह। तर्हि वयं किं कुर्मः? अस्माभिः पूर्वमपि पठितमस्ति, स्थानेन्तरतमः इति सूत्रपठनवेलायां पठितमासीत्। तत्रापि विशेषेण नाम स्थान अर्थगुणप्रमाण कृत आन्तर्यम् अस्माभिः यदा चतुर्विधम् आन्तर्यम् अस्माभिः यदा तत्र चिन्तितं, तदा आन्तर्यसन्दर्भे अस्माभिः तत्र एतादृशाः विचाराः कृताः आसन्। नाम यत्र कयोश्चिदवर्णयोः परस्परं सावर्ण्यम् उच्चारणस्थानेन आभ्यन्तरप्रयत्नेन च न ज्ञायते, तत्र अस्माभिः तयोः वर्णयोः मध्ये सावर्ण्यधर्मस्य परिचयार्थं बाह्यप्रयत्नाः आलम्बनीयाः। एवं खलु? यदा क्वचित् बाह्यप्रयत्नसाम्यम् अपि तत्र शास्त्रप्रक्रियायाः निर्वाहाय पर्याप्तं भवति। यथा अस्माभिः तत्रैव स्थानेन्तरतमः इत्यत्र व्यवस्था दृष्टा आसीत्। तत्रापि गुणकृत आन्तर्यपठनसमये तत्र वाग्घरिः इति रूपमादाय विस्तरेण अस्माभिः चर्चा कृता आसीत्। सा चर्चा यदि भवताम् उपस्थिता अस्ति अधुनापि, अथवा सकृत् तत्र दृष्ट्वा आगत्य अत्र विचारं यदि भवन्तः पश्यन्तः सन्ति अधुना, तर्हि तत्रत्यः सः विचारः पूर्णतया एव स्पष्टतां गच्छति। समीचीनम्। अतः तादृशी व्यवस्था, अर्थात् तत्र नाम आन्तरतम्यपरीक्षा कर्तव्या। नाम बाह्यप्रयत्नानाम् आरम्भनम् अत्र स्वीकर्तव्यम् आन्तरतम्यपरीक्षायाः साधनाय इत्यर्थः। समीचीनम्। तदेव तत्र उच्यते। अत्र अघोषस्य महाप्राणस्य सस्य तादृश एव थकारः इति मूले पश्यन्तु। अत्र अघोषस्य महाप्राणस्य सस्य अर्थात् सकारस्य तादृशः एव थकारः इति पङ्क्तेः सामान्यः अर्थः ज्ञायते। नाम अघोषः महाप्राणः अस्ति, कः सकारः, कस्याम् अवस्थायाम्? उदस्थानम् इति अस्याम् अवस्थायाम्। अपि च एतत्तु सामान्येन तत्र उक्तं, किम्? अघोषस्य महाप्राणस्य। इतोपि अस्य आभ्यन्तरप्रयत्नद्वयं वर्तते, किं? विवारः श्वासश्च। तद् अविशेषेण न उक्तं, ते सर्वेपि अत्र बाह्यप्रयत्नाः अवगन्तव्याः। आभ्यन्तरप्रयत्नाः न बाह्यप्रयत्नाः। सम्यक्। कथयति अग्रे व्याख्यातारं पश्यन्तु। अघोषस्य इत्यनेन कथयति, श्वासवतः विवारवतश्चेत्युक्तप्रायम्। उक्तवान् खलु मूले, किम्? अत्र अघोषस्य महाप्राणस्य। तर्हि अघोषस्य इत्यस्य एकस्य ग्रहणं कृत्वैव तत्र श्वासस्य विवारस्यापि ग्रहणं स्वतः एव भवति। कुतः? यतः यः अघोषः भवति सः निश्चयेन एव तत्र श्वासोऽपि भवति, विवारोऽपि भवति। अर्थात् तस्य आभ्यन्तरप्रयत्नः श्वासोऽपि भवति, विवारोऽपि भवत्येव इत्यर्थः। अतः अघोषः, श्वासः, विवारः, महाप्राणश्च वर्तते एषः यः सकारः,
कथयति इत्यनेन श्वासवतः विवारवतश्च इति उक्तप्रायं समनियतत्वात्, अर्थात् यः अघोषः भवति सः सर्वदा श्वासः विवारोऽपि भवति। एतादृशसमनैयत्यत्वात् नाम एतादृशसमनीयतत्वम् अर्थात् समानं विधानं तत्र तस्य विषये भवति इत्यर्थः। अतः एकस्यैव अघोषस्य अथवा अधिकाधिकं महाप्राणस्य ग्रहणं तत्र मूले कृतवान्। अन्ये ये तत्र भवन्ति अस्माकं बाह्यप्रयत्नः अस्य, ते स्वतः एव अत्र सम्बद्धाः भवन्ति इत्यर्थः। अतः मूलपङ्क्तौ अघोषस्य इत्येव उक्तं, महाप्राणस्य इत्यपि उक्तं, परन्तु अन्यौ श्वासविवारौ इत्यपि तत्र स्वयमेव उपस्थितौ भवतः। कुतः? यतः अघोषः सर्वदा श्वासः अपि अघोषोऽपि भवति, श्वासः अपि विवारोऽपि भवति इत्यतः। समीचीनम्। अग्रे कथयति स्थानीभूतस्तावत् सकारः अघोषश्वासविवारमहाप्राणात्मकप्रयत्नचतुष्टयवान् इत्युच्यते। स्थानीभूतः एषः सकारः यः वर्तते, तस्य अपि एते एव चत्वारः बाह्यप्रयत्नाः वर्तन्ते। के? अघोषः अस्ति सः, श्वासः अस्ति सः, विवारः अस्ति सः, महाप्राणः च अस्ति सः। सम्यक् कथयति तस्य तथादधनेषु एवं खलु प्रथमतृतीयपञ्चमाः न भवन्ति। तस्य अर्थात् तस्य कस्य? तस्य सकारस्य। नाम तवर्गः यः वर्तते तस्मिन् तवर्गे एते ये सन्ति पञ्च, तेषु प्रथमः अपि न भविष्यति, तृतीयः अपि न भविष्यति, पञ्चमः अपि न भवति। कुतः? तेषाम् अल्पप्राणत्वात्। ते त्रयोऽपि तत्र अल्पप्राणाः वर्तन्ते। एवं खलु? सकारः तु महाप्राणः वर्तते। अग्रे कथयति नापि चतुर्थो भवति। नाम थ द ध ध इति चतुर्थः अपि न भवति। कुतः? तस्य घोषनादसंवारयत्नकत्वात्। अस्माकं कृते तु तत्र श्वासः विवारः, अघोषः श्वासः विवारः अपि च महाप्राणः अपेक्षितः। एवं किल? अतः प्रकृते चतुर्थः वर्णः तु न भवति। कुतः? सः चतुर्थः वर्णः तथा ध ध इति यः अस्ति सः घोषनादसंवारयत्नकत्वात्, तस्य घोषनादसंवाद इति एते यत्नाः वर्तन्ते। अतः सम्यक् एवं किल? अग्रे कथयति नापि चतुर्थो भवति, नाम धकारोऽपि न भवति। तत्तु उक्तमेव, एषा पङ्क्तिः उक्ता एव, नाम घोषनादसंवारप्रयत्नकत्वात्। एषः सकारः कीदृशः वर्तते? अघोषश्वासविवारमहाप्राणात्मकः। धकारः कीदृशः वर्तते? घोषनादसंवारयत्नकत्वात्। यद्यपि महाप्राणत्वं तस्मिन् वर्तते, कस्मिन् तत्र धकारे चतुर्थः यः वर्तते तस्य महाप्राणत्वं वर्तते, तथापि सः अघोषः नास्ति, न च श्वासः अस्ति, न च विवारः अस्ति। सः कीदृशः वर्तते? घोषनादसंवारः सः च वर्तते। अतः तस्य विवरणं, तस्य उपस्थितिः तु अत्र अस्य स्थाने भवितुं नार्हति, सकारस्य स्थाने भवितुं नार्हति। समीचीनम् इति तत्र उच्यते। अग्रे कथयति द्वितीयः थकारः, नाम द्वितीयः थवर्णः यः वर्तते सः अपि न भवितुम् अर्हति। कुतः? द्वितीयः थकारः एव भविष्यति। तद् इदानीम् एकः एव अवशिष्टः खलु, प्रथमः, तृतीयः, पञ्चमः तु वारितः। कुतः? अल्पप्राणाः सन्ति। अतः अवशिष्टः चतुर्थः सः अपि न भवति, नाम तेन सह अपि विवाहो न भवति। क्षन्तव्यः, असङ्गतमुक्तं। तेन सह अपि अत्र सवर्णसंज्ञा न भवति
इति तत्र एकः एव अवशिष्टः थकारः। पुनः कथयामि। प्रथमः यः वर्तते, तृतीयः यः वर्तते, पञ्चमः च यः वर्तते, ते तु अनेन सकारेण सह तत्र प्रयत्नभेदं साक्षादेव भजन्ते, यतः अल्पप्राणाः सन्ति। सकारस्तु महाप्राणः अस्ति। धकारः एकः लब्धः चतुर्थः, सः तु न भवति। कुतः? सः घोषनादसंवारप्रयत्नवान् अस्ति। एषः सकारस्तु विवार तत्र श्वासः विवारः अघोषश्च वर्तते, अतः भेदः अस्ति। अवशिष्टः एकः कः? थकारः। तस्य विषये उच्यते। द्वितीयः थकारः, द्वितीयस्तु थकारः अघोषश्वासविवारमहाप्राणात्मकचतुष्टयवान् एकः लब्धः। कः? थकारः, पञ्चस्वपि। सः यथा सकारः अघोषः अस्ति तथा अयं थकारोऽपि अघोषः अस्ति। यथा सकारः श्वासः अस्ति तद्वद् अयं थकारोऽपि श्वासः अस्ति। यथा सकारः विवारः अस्ति तद्वद् अयं थकारः अपि विवारः अस्ति। यथा सकारः महाप्राणः वर्तते तद्वद् अयं थकारः अपि महाप्राणः अस्ति इत्यर्थः। एवं खलु? प्राणात्मकचतुष्टयवान् इत्युच्यते। कथयति? अतः सः एव थकारः पूर्वनिमित्तभूत दकारसवर्णः सकारस्य भवति इत्यर्थः। अतः सः यः थकारः लब्धः एकः, यः दकारस्य सवर्णी वर्तते, सः एव अस्य सकारस्य स्थाने भवति इति अर्थः। तर्हि पश्यन्तु, अस्माभिः बाह्यप्रयत्नानां प्रयोगः अधुना अस्ति क्रियमाणः। सम्यक्। अर्थात् तत्र बाह्यप्रयत्नाः एतादृश आन्तरतम्यपरीक्षायाः करणे अतीव उपयोगिनः भवन्ति। तदा अस्माकम् इदानीं यत्र आभ्यन्तरप्रयत्नैः स्थानसाम्येन च निर्णयः नैव ज्ञायमानः आसीत्, तस्य निर्णयः अत्र अस्माभिः बाह्यप्रयत्नैः कृतः। तर्हि तत्र दृष्टं यत् वर्गे थकारवर्णः यः वर्तते तस्य थकारवर्णस्य प्रकृते, नाम सः थकारवर्णः प्रकृते प्रवृत्तः भवति सकारस्य स्थाने, तस्य आदेशः भवति इति। अतः अग्रे कथयति व्याख्याता, एवञ्च उद् स्थानम् इति स्थिते। एवं खलु? तत्र कथयति, नाम इदानीं मूलतः नाम स्थानम् इत्यस्य सकारस्य स्थाने थकारः आगमिष्यति इति सम्यक्। परन्तु तत्र इदानीम् आरम्भात् स्थितिं कथयन् अस्ति। उद् स्थानम् इति वर्तते स्थितिः। तत् स्थिते दकारस्य खरिच, नाम दकारः यः वर्तते उद् इत्यत्र, तस्य खरिच इत्यनेन चर्त्वं भवति। तत् सूत्रमग्रे पठिष्यते इति उक्तमेव। इति चर्त्वेन तकारे, दकारस्य स्थाने तकारः आगच्छति। अतः उत् स्थानम् इति लभ्यते। तत्र अग्रे कथयति, सकारस्य पूर्वसवर्णे थकारे, नाम स्थानम् इत्यस्य यः सकारः अस्ति तस्य स्थाने थकारः भवति। उत् थानम् इति एकथकारं द्विथकारञ्च रूपं सिद्धम् इति कथयति एषः व्याख्याता। तर्हि एतावता किं लब्धम्? एकतकारं द्विथकारयुक्तञ्च रूपम् अस्माकं सविधे उपलब्धं वर्तते। समीचीनम्। अग्रे कथयति, एवम् उत्तम्भनम् इत्यत्रापि योज्यं, नाम एतादृशी प्रक्रिया एतावत्पर्यन्तम् अस्माभिः दृष्टा ज्ञाता वा, सा उत्थम्भनम् इत्यत्रापि सा प्रक्रिया अस्माभिः ज्ञातव्या भवति इत्यर्थः। खलु? तर्हि कथयति, तत्र द्वितकारम् एकथकारं चेति विशेषः। तत्र नाम कुत्र? तत्र उत्तम्भनम् इत्यत्र उक्तवान्। द्वितकारम् एकथकारं पश्यन्तु। उ एतदनन्तरम् एकः तकारः वर्तते, पुनः थकारानन्तरं पुनः अपरः तकारः वर्तते, पुनः मध्ये कः विशिष्यते?
थ इत्येव अवशिष्यते। अतः उत् थ तम्भनम् इति स्थितिः जायते। सम्यक्। अग्रे पश्यन्तु। तस्य नाम तस्येति। तर्हि तत्र मूले उक्तं खलु तस्य। मूले तस्य तस्य झरोझरि इति पाक्षिको लोपः इति खलु उच्यते। अतः तस्य समन्वयनं कर्तव्यं। परन्तु ततः पूर्वम् अस्माकं सविधे पूर्वसवर्णविधानानन्तरम् उभयत्रापि का स्थितिः लब्धा अस्ति तत्र अवश्यं बुद्धिः कर्तव्या। सा च अत्र व्याख्यायां लिखिता एव अस्ति। भवन्तः अपि पुस्तके लिखन्तः स्युः टिप्पणीपुस्तिकायाम् इति अहं भावयामि। तर्हि उत्थानम् इति उत्थानपक्षे एका स्थितिः लब्धा वर्तते। द्वितकारपक्षे तु तत्र उत् ऊत् तम्भनम् इति स्थितिः लब्धा वर्तते। अतः इतः अग्रे कथयति। किं कथयति चेत् तस्येति सकारादेशस्य थकारस्य इत्यर्थः। उक्तवान् खलु मूले तस्य झरोझरि सवर्णे इति पाक्षिको लोपः। तर्हि उभयत्रापि का स्थितिः लब्धा वर्तते। स्थितिः दृष्टा किल। उत्थानम् इत्यत्र, अपि च उत्थतम्भनम् इत्यत्र च कथयति अग्रे। एवञ्च प्रथमथकारस्य लोपपक्षे एकतकारम् एकथकारं च रूपम् इत्यर्थः इति भावः। तर्हि तत्र उत्थानम् इत्यत्र झरोझरिसवर्णे इत्यनेन थकारस्य लोपः क्रियते। सम्यक्। किम् अवशिष्टं। भवन्तः यदि तत्र रूपसिद्धिं लिखन्तः गच्छन्ति तर्हि इतोपि स्पष्टता तत्र स्यात्। तर्हि किमुच्यते। तर्हि किम् अवशिष्टम्। उत्थानं। तत्रापि थकारस्य लोपं कुर्वन्तु। उत्थतम्भनम् इत्यत्र किम् अवशिष्टम्। उत्तम्भनम् इति। अतः किं कथयति। एवं च प्रथमथकारस्य लोपपक्षे एकतकारम् एकथकारं च रूपं सिद्धम् इति। वस्तुतः एकतकारम् एकथकारं च रूपं कुत्र लभ्यते। यस्मिन् एकः तकारः एकश्च थकारः लभ्यते तादृशं रूपं क्व उत्थानम् इत्यस्य विषये लभ्यते। उत्थानम् इत्यत्र लभ्यते। तत्र थकारस्य लोपानन्तरम् एकः एव तकारः एकः एव च थकारः अवशिष्टः इति कृत्वा। अत्र तु थकारस्य लोपानन्तरम् उत्तम्भनं द्वितकाररूपमेव द्वितकारयुक्तं रूपम् अस्माभिः लभ्यमानं वर्तते। सम्यक्। तत्र अग्रे उच्यते। ननु प्रथमथकारस्य लोपाभावपक्षे कुतः केन झरोझरिसवर्णे इत्यनेन यः लोपः क्रियते सः पाक्षिकः खलु लोपः। अतः तत्र उच्यते प्रथमथकारस्य लोपाभावपक्षे एकतकारं द्विथकारं च रूपम् इति अनुपपन्नम्। तत्र कश्चन विचारः क्रियते न। तदेव अत्र नाम उत्थानम् इत्यत्र
तत्र एषः विषयः उच्यमानः वर्तते। किं कथयति? प्रथमथकारस्य नाम थकारः यः वर्तते तत्र यदा लोपः न क्रियते तदा एकतकारं द्विथकारं यत् थकारद्वयं तु उत्थानम् इत्यत्रैव भवितुमर्हति, उत्तम्भनम् इत्यत्र भवितुं नार्हति। तत्र तु एकः एव थकारः भवति, लोपानन्तरं तु थकार एव न भवति। अतः अयं विचारः उत्थानम् इत्यत्र क्रियमाणः वर्तते इत्यपि अस्माभिः बुद्धौ स्थापनीयम्। कथयति ननु तत्र लोपाभावपक्षे नाम यत्र लोपः न भवति कस्य थकारस्य तेन एकतकारं द्विथकारं च रूपम् अनुपपन्नं, नाम एकतकारयुक्तं द्विथकारयुक्तं च रूपं न सिद्धं भवति। क्व लोपाभावपक्षे अपि यत्र लोपः न भवति कस्य थकारस्य, क्व उत्थानम् इत्यत्र। कुतः कथयति? प्रथमथकारस्य नाम उत्थानम् इत्यत्र प्रथमः यः थकारः वर्तते तस्य खरिच इति चर्त्वे सति, खरिच इत्यनेन चर्त्वं क्रियते, चर्त्वे सति द्वितकारम् एकथकारम् इत्यापत्तेः, नाम खरिच इत्यस्य सूत्रस्य प्रवृत्त्या प्रथमस्य थकारस्य तकारः भवति, तेन द्वितकारं का स्थितिः लप्स्यते? उत्थानम्। एवं रीत्या द्वितकारम् एकथकारम् इति एवम् इति एतादृशं रूपं तत्र लब्धं भविष्यति इत्यत आह। कथयति? तर्हि समाधानं ददाति, नाम चर्त्वं न भवति, एकतकारं द्विथकारं युक्तं रूपम् अपि भवति। तत्र समाधानं ददाति। किं? लोपाभावेति असिद्धत्वादिति मूले पश्यन्तु। लोपाभावपक्षे तु थकारस्य एव श्रवणं न तु खरिच इति चर्त्वम् इति, नाम यस्मिन् पक्षे अत्र लोपः न भवति तत्र तु केवलस्य नाम थकारस्य एव श्रवणं भवति, खरिच इत्यनेन चर्त्वं न भवति। कथयति? खरिच इति सूत्रापेक्षया तत् कारणमुक्तं खलु मूले किं? चर्त्वं परति थकारस्य असिद्धत्वात् इति। तत्र उच्यते खरिच इति सूत्रापेक्षया उदस्थास्तम्भोः पूर्वस्य इत्यस्य परत्वात् इति, नाम एतस्य परत्वात्। तर्हि पश्यन्तु, थकारः यः आगतः सः केन आगतः? सः कस्मात् लब्धः? उदस्थास्तम्भोः पूर्वस्य। सः क्व वर्तते? अष्टाध्याय्यां त्रिपाद्यां, त्रिपाद्यामपि क्व वर्तते? चतुर्थे पादे, अष्टमाध्यायस्य चतुर्थे पादे एकषष्टितमं सूत्रं वर्तते, येन सकारस्य स्थाने थकारविधानं कृतं वर्तते। उत्थानम् इत्यत्र वा उत्तम्भनम् इत्यत्र वा। तर्हि ततः परतः वर्तते कः? खरिच। एवं किल? एकषष्टितमं सूत्रं वर्तते उदस्थास्तम्भोः पूर्वस्य इति। नैव, पूर्वं वर्तते किं? खरिच। पञ्चपञ्चाशं सूत्रं वर्तते खरिच। अतः त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वं भवति इति खलु वयं जानीमः। अतः खरिच इति शास्त्रदृष्ट्या एषः थकारः एव नास्ति, सकारः एव अस्ति। उत्स्थानम् इत्यत्र वा उत्स्तम्भनम् इत्यत्र वा। तर्हि एषः थकाररूपेण एव, एतं थकाररूपेण एव सकारं न पश्यति खरिच इति सूत्रं। तर्हि चर्त्वमपि थकारस्य भवितुं नार्हति, अतः तकारः पुनः तत्र न लभ्यते। सम्यक्। अतः तत्र एकतकारं द्विथकारं च रूपं भवत्येव इत्यर्थः। तदेव कथयति असिद्धत्वात्। कथयति खरिच इति सूत्रापेक्षया उदस्थास्तम्भोः इत्यस्य परत्वात् इति भावः इति।
अतः खरिच इत्यस्य दृष्ट्या मध्यमः अतः प्रथमः थकारः एव न सिद्धः, तर्हि कथं वा तस्य चर्त्वं करिष्यति। अतः झरोझरिसवर्णे इत्यनेन यस्मिन् पक्षे लोपो न भवति तस्मिन् पक्षे सः थकारः श्रूयते, तस्य थकारस्य श्रवणं भवत्येव। अतः झरोझरि सवर्णे इति लोपस्य अभावपक्षे एकतकारं द्विथकारं रूपं भवति इति इत्यर्थः। उत् थानं लोपपक्षे तु तस्य थकारस्य लोपः भवति, अतः उत्थानम् एवं रीत्या एकथकारयुक्तं द्विथकारयुक्तं च रूपं लभ्यते। समीचीनं। तदेव उक्तवान् मूले किं लोपाभावपक्षे तु थकारस्य एव श्रवणं, न तु खरिच इति चर्त्वं प्रति थकारस्य अर्थात् उदस्थास्तम्भोः पूर्वस्य इत्यस्य असिद्धत्वात्। अयञ्च विचारः पूर्वत्रासिद्धम् इति सूत्रसम्बद्धः भवति। पूर्वत्रासिद्धम् इति च विचारः अस्माभिः पठित एव अस्ति, अतः तत्र अस्माकं स्पष्टता अस्ति एव। समीचीनम्। अग्रे कश्चन विचारः, मूले विमर्शः यावान् अस्ति तावान् सम्पन्नतां गतः, परन्तु व्याख्यात्रा तत्र केचन विशेषाः इतोपि मूलसम्बद्धाः उच्यमानाः वर्तन्ते, ते अस्माभिः इदानीं पठ्यन्ते। तत्र कथयति पश्यन्तु। उत्तम्भनम् इति त्रितकारपाठस्तु प्रामादिकः इति कथयति। एवं खलु? एतावता तु उत्थानम् इत्यत्र अस्माभिः विमर्शः कृतः, नाम तत्र एकतकारः द्विथकारः प्रयोगः, अपि च एकतकारः एकथकारश्च प्रयोगः साधुः भवति इति विवेचनम् अस्माभिः तत्र कृतं, तत्र ज्ञातं, पठितम्। एवं किल? तर्हि अग्रे कथयति तत्र उत्तम्भनमिति त्रितकारः पाठस्तु प्रामादिकः, नाम तथा रीत्या प्रयोगः न भवति। कुतः कथयति? उक्तप्रक्रियायाः उभयत्रापि साधारण्यात्, नाम या प्रक्रिया अधुनैव उक्ता सा प्रक्रिया उत्तम्भनम् इत्यत्रापि प्रवर्तते इत्यर्थः। तत्र कथं स्थितिः पश्यन्तु। उत्थतम्भनं खरिच इत्यनेन थकारस्य लोपं कुर्वन्तु, क्षन्तव्यं, झरोझरिसवर्ण इत्यनेन तकारस्य तत्र कस्य अस्य थकारस्य लोपं कुर्वन्तु। उत्तम्भनम् अर्थात् तत्र उत्तम्भनं, थकारस्य लोपः जातः खलु, उत्तम्भनं तकारद्वययुक्तं रूपं लभ्यते। सम्यक्। तर्हि उक्तप्रक्रियायाः उभयत्रापि साधारण्यात् इत्यस्य कः अर्थः? अर्थात् यथा झरोझरिसवर्णे इति सूत्रेण यस्मिन् पक्षे लोपः न भवति तस्मिन् पक्षे उत्थतम्भनम् इत्यत्र यः थकारः अस्ति खलु, तस्य थकारस्य चर्त्वं न भवति भोः, साक्षात् तथैव यथा उत्थानम् इत्यत्र न भवति असिद्धत्वात् इति यथा अस्माभिः अधुनैव पठितं तथा। कुतः? यथा थकारः असिद्धः, यथा तत्र असिद्धः तद्वत् अत्रापि असिद्धः वर्तते। स्तम्भनम् इत्यस्य सकारस्य थकारः जातः कस्य दृष्टौ? खरिच इति सूत्रस्य दृष्टौ। तेन किं? तेन अत्र चर्त्वानन्तरं, नाम झरोझरि इत्यनेन यस्मिन् पक्षे लोपः न भवति तत्र चर्त्वेन थकारस्य तकारः एव न लभ्यते, तर्हि उत्तम्भनम् इति रूपम् असाधु, नैव सिद्ध्यति। अतः तत्र झरोझरिसवर्णे इति इत्यस्य अभावपक्षे तु उत्थतम्भनं नाम द्वितकारम् एकथकारं च रूपं तत्रापि भवत्येव। अतः उत्थम्
स्तम्भनम् इति प्रयोगः तत्र विकल्पेन विकल्पपक्षे भवति। त्रितकारः यः प्रयोगः वर्तते उत् त् तम्भनं सः प्रयोगः तु प्रामादिकः एव, सः प्रयोगः नैव युज्यते इति तत्र उच्यते। तर्हि तत्र केचन साधयन्ति, नाम उत् त् तम्भनं तत्र यः तकारः, थकारस्य तकारं खरिच इत्यनेन एव साधयन्ति। तर्हि भवतां जिज्ञासा स्यात्, किं भोः कथं साधयेयुः? तत्र अधुनैव उक्तं खलु, नाम उक्ता या प्रक्रिया वर्तते, का प्रक्रिया? यत् लोपाभावपक्षे तु थकारस्य एव श्रवणं, न तु खरिच इति चर्त्वं, चर्त्वं प्रति थकारस्य असिद्धत्वात् इति यदुक्तं वर्तते, सा उत् थ तम्भनम् इत्यत्रापि प्रवर्तते तद्वदेव। अतः थकारस्य चर्त्वं तत्रापि न कर्तुं शक्यते। अतः तत्र त्रितकारयुक्तं रूपम् अस्माभिः न वक्तुं शक्यते। परन्तु केचित् इत्यतः पश्यन्तु, केचन कथं तत्र त्रितकारयुक्तमपि रूपं साधयन्ति। तत्र पश्यन्तु किं कथयति। केचित्तु न मुने इत्यत्र न इति योगविभागम् अभ्युपगम्य एकं सूत्रम् अस्माभिः अग्रे पठिष्यते। न मुने इति तत्र योगविभागं कुर्वन्ति। न इति एकं सूत्रं कुर्वन्ति, मुने इति एकं सूत्रं कुर्वन्ति। एवं किल? योगविभागम् अभ्युपगम्य नाम योगविभागं तत्र विज्ञाय अथवा प्रतिपाद्य पूर्वसवर्णस्य थकारस्य, नाम पूर्वसवर्णेन यः थकारः लब्धः, क्व उत्तम्भनम् इत्यत्र, अर्थात् उत् थ तम्भनम् इत्यवस्थायां तकारस्य चर्त्वं प्रति असिद्धत्वाभावात्, नाम चर्त्वं प्रति असिद्धत्वं प्रतिपादयन्ति ते। असिद्धत्वाभावात् चर्त्वे नाम चर्त्वं कुर्वन्ति। उत् त् तम्भनम् इति त्रितकारं रूपं कथञ्चित् साधयामासुः। ते किं कथयन्ति, तत्र चर्त्वं प्रति थकारस्य, अर्थात् चर्त्वं किं खरिच, खरिच इति सूत्रं प्रति उदस्थास्तम्भोः पूर्वस्य इति सूत्रस्य असिद्धत्वं नास्ति। तत्र ते युक्तिं दर्शयन्ति। नाम त्रिपाद्यां खरिच इति सूत्रं परतः, खरिच इति सूत्रात् परतः उदस्थास्तम्भोः पूर्वस्य अस्ति चेदपि उदस्थास्तम्भोः इति थकारविधिः, अर्थात् तेनैव खलु थकारः क्रियते। कथं क्रियते, बाह्यप्रयत्नसाम्यं पुरस्कृत्य क्रियते, तत् सर्वम् अस्माभिः पठितमेव। सः विधिः असिद्धः न भवति खरिच इत्यस्य दृष्टौ। इति कथं प्रतिपादयन्ति? न मुने इत्यत्र योगविभागं कुर्वन्ति। न योगविभागं कृत्वा न इति यत् सूत्रमेकं लभ्यते, तेन तत्र तस्य सूत्रार्थं कुर्वन्ति यत् अत्र पूर्वं प्रति परम् असिद्धं नास्ति इति कथयन्ति। एवं खलु? तत्रापि यद्यपि वयं तत्र अष्टाध्याय्यां नमुने इति सूत्रं पश्यामः यदि, तर्हि अष्टमाध्यायस्य द्वितीयपादस्य तृतीयम् एतत् सूत्रं भवति। खरिच इति सूत्रं कुत्र वर्तते इति चेत् अष्टमाध्यायस्य चतुर्थपादस्य पञ्चपञ्चाशं सूत्रं वर्तते खरिच। अपि च उदस्थास्तम्भोः पूर्वस्य इति सूत्रं क्व वर्तते इति चेत् 61तमं सूत्रं वर्तते उदस्थास्तम्भोः पूर्वस्य। नमुने इति कुत्र वर्तते? नमुने इति तु तृतीयं सूत्रं वर्तते। नाम तदेव पूर्वत्रासिद्धम् इति सूत्रानन्तरमेव नमुने इति अस्ति।
एवं किल। तत्र अष्टमाध्यायस्य द्वितीयपादस्य प्रथमं सूत्रं भवति पूर्वत्रासिद्धम् एवं खलु। ततः तत्र परतः यदि सूत्रक्रमं भवन्तः पश्यन्ति तस्मिन्नेव क्रमे तृतीयम् एतत् नाम सूत्राणां स्थितिः कुत्र अस्ति, कथं केन आधारेण तैः अत्र योगविभागाश्रयणेन एतावान् अर्थः स्वीक्रियमाणः अस्ति। पश्यन्तु, पूर्वत्रासिद्धं, तदनन्तरं सूत्रमस्ति न लोपः सुखस्वरसंज्ञातु विधिषु कृतिः, तदनन्तरं न मुने। तर्हि न मुने, तत्र न मुने इत्यस्य अर्थः अस्ति, यद्यपि तत्र नाभावे कर्तव्ये कृते च मुभावो न असिद्धः इति अग्रे पठिष्यते। अमुना इत्यादिषु अस्माभिः अस्य प्रयोजनं द्रक्ष्यते। परन्तु पश्यन्तु, द्वितीये पादे वर्तते नमुने इति सूत्रं, चतुर्थस्य पादस्य अन्ते अर्थात् अष्टाध्याय्याः अन्ते वर्तते खरिच उदस्थास्तम्भोः पूर्वस्य इति च सूत्रम्। तर्हि नमुने इत्यत्र योगविभागमाश्रित्य किं प्रतिपादयन्ति? न अर्थात् त्रिपादिं तत्र त्रिपाद्यां पूर्वं प्रति परशास्त्रम् असिद्धं न इति प्रतिपादयन्ति। किमर्थम्? अपेक्षितानां रूपाणां सिद्ध्यर्थं। किं भोः, न मुने इति कुत्र सूत्रं वर्तते? द्वितीयपादे खरिच इत्यादीनि सूत्राणि च क्व वर्तन्ते? किञ्च अस्तु अङ्गीकुर्मः, तत्र इष्टसिद्ध्यर्थं भवद्भिः इदं क्रियमाणं वर्तते। परन्तु इष्टसिद्धिः तत्र त्रितकारयुक्तं रूपं भवतु इति किं मूलकारस्य अपेक्षितमस्ति वा न वा? कथञ्चित् अङ्गीकुर्मः, न मुने इत्यत्र भवन्तः योगविभागं कृत्वा न इत्यस्य अर्थम् एवं कुर्युः, त्रिपाद्यां परं पूर्वं प्रति परशास्त्रस्य असिद्धत्वं न इत्येवं रीत्या अर्थं कुर्युश्चेदपि, अपि च तस्य प्रवृत्तिं तत्रैव कुर्युः समग्रायां त्रिपाद्यां यत्र यत्र इष्टसिद्धिः अपेक्षिता इति अङ्गीकुर्मः। परन्तु एतादृशी इष्टसिद्धिः किं मूलकारस्य अपेक्षिता अस्ति वा? भवद्भिः मूलकारस्य अभिप्रायः ज्ञातः वा? एवं खलु, तदेव कथयति अत्र। तत्तु मूलकृतः न सम्मतम्। किन्न सम्मतं? यत् गतपङ्क्तौ ते साधयितुं केचन जनाः उद्युक्ताः सन्ति। किं? पूर्वसवर्णस्य थकारस्य चर्त्वं प्रति असिद्धत्वस्य अभावं ते कथयन्तः सन्ति। अर्थात् खरिच इत्यस्य दृष्टौ उदस्थास्तम्भः इत्यनेन विहितः थकारः अस्ति चेत् खरिच इति उत् थ तम्भनम् इत्यत्र थकारस्य चर्त्वेन तकारादेशं कर्तुं शक्नोति। तेन उत् त तम्भनम् इति त्रितकारं रूपं लप्स्यते इति कथयन्ति ते महान्तः। तत्र कथयति तत्तु मूलकृतः न सम्मतम्। यदि तादृशं त्रितकारयुक्तं रूपम् उत्तम्भनम् इत्यत्र अपेक्षितं स्यात् तर्हि मूले एव दीक्षितः तथा कथयति स्म, परन्तु सः तथा न उक्तवान्। कथयति मूले साधारण्येन एव प्रक्रिया निरूपणः। नाम मूले तत्र लोपाभावपक्षे तु थकारस्य एव श्रवणं न इतः आरभ्य झरोझरिसवर्णे इति पाक्षिको लोपः, लोपाभावपक्षे तु थकारस्य एव श्रवणं न तु खरिच इति चर्त्वम् इति यद्मूले उक्तम् तदनुसारं सा प्रक्रिया तु प्रयोगद्वयस्य कृतेपि उक्ता वर्तते। उत्थानम् इत्यस्य कृतेपि उक्ता, उत्तम्भनम् इत्यस्य कृतेपि उक्ता वर्तते। उत्थानम् इत्यस्य कृते एव अस्ति, उत्तम्भनम् इत्यस्य कृते नास्ति इति नास्ति। अतः मूलकारस्य मतानुसारं त्रितकारयुक्तं रूपं तु न सिद्ध्यति। उत्थानम् इत्यत्र एकथकारम् अथवा एकतकारं द्विथकारम्, उत्तम्भनम् इत्यत्र एकतकारम् एकथकारम् अथवा द्वितकारम् एकथकारमेव च रूपं लभ्यते इति मूलकारस्य
आशयः वर्तते भोः इति कथयति। समीचीनम् अतिरिक्तः विचारः यद्यपि तथापि अवधानेन श्रूयते, अवगम्यते तर्हि अस्तु। इतः अग्रे विचारः कश्चन इतोपि विशिष्टः उक्तः अस्ति। तं विचारं वयम् अग्रिमे पाठे पठिष्यामः। इदानीं तावत् अस्य पाठस्य अत्रैव उपसंहरणं क्रियते। मङ्गलं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च हल् सन्धिप्रकरणस्यास्य षष्ठः पाठः एषः सम्पन्नतां गतः। अग्रिमे पाठे पुनः मिलामः।